तोत्तरसतनामस्तोत्रम् ईश्वर उवाच सतनामप्रभक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण प्रीता भवेत् सती ॐ सतीशाद्भि भव प्रीता भवानी भवमोचनी आर्या दुर्गा जया शूलधारिणी पिनाकधारिणी चित्रा चंड घंटा महात मनोबुद्धिहंकारा चित्तरूपा चिता चिथ्वी सत्ता सत्यानंदस्विणी अनन्ता भाविनी भाव्या भव्या भव्या सदा गतिः साम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पट्टाम्बरपरिधाना कलमञ्जीररञ्जिनी अमेया विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुरगा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुुण्डा चैव बारोही लक्ष्मीश्च पुरुषकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेम सर्ववाहनवाहना निशुम्भशुम्भहननी महिषा सुरमर्दिनी मधुकैतभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुर विनाशा सर्वदानवघति सर्वासमयी सर्वास्त्रौरिणी सर्वा तथा धारिणी कुमारी चैककन्या कईसोरी युवती यति चैव चौढ़ा च वृद्धमाता बल प्रद महोदरी मुक्त घोर रूपा महाबला अग्निज्वाला रौद्रमुखी कालदातृस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती शिवदूतीकराली च परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं नित्यं दुर्गा नाम सताष्टकं नासाध्यम् विद्यते देवी त्रिषु लोके पार्वती धनं धान्यं श्रुतं जाया हयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शास्वतीं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं परया भक्त्या पठेन्नाम सतष्टकम् तस्य देवी सर्वैः सुरवरैरपि राजानो दासताम् यान्ति राज्यश्रियमवाप्नुयात् गोरोचनादत्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रम् विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः भौमावास्यानिशामग्रे चन्द्रे सदभिशाङ्गते विलिख्य प्रपठेत् स्तोत्रम् स भवेत् सम्पदाम् पदम् इति श्रीविश्वसारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् ओ